यते सुवर्णवर्णाभ्यां त्रिनेत्रं सर्वाशिनीं सर्वलक्षणा सम्पूर्णामध्यन्दोकृतशेखरां चतुर्भुजा शङ्खचक्रं धरावालं स्वरूपिणी उद्यं त्रिशूलं निधिनाः महिषासिंहवायुनुक्तादामङ्गलसत्कण्ठामुनिर्भीतुतिपाठके सिद्धे देवी गणदष्टां कुमारीभिः च सेवितं सर्वकार्यं प्रदं दुर्गा वरदं भक्तवत्सलं नमस्तुते शरणं जगदम्बे शरणं सर्वबाधाप्रशमनं त्रैलोक्यसखिलेश्वरी एकमेवा त्वया कार्यमस्मद्वैरिनाशनं स्थानेश्वरी नमस्तुभ्यं रूपसख्यप्रदायिनि स्थानकामप्रदे देवी सदा मङ्गलकारिणि ॐ या देवी सर्वभूतेषु ग्रामदेवतायै रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः